पठामि संस्कृतं नित्यं वदामि संस्कृतं तथा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणं कुर्याम विश्वं शान्तिसमन्वितम्। इदानीं वयं अत्र व्याकरणं दृश्यते। व्याकरणवर्गः नास्ति, पञ्चतन्त्रवर्गः अस्ति। अस्तु, स्क्रीन् द्रष्टुं शक्नुवन्ति खलु? आम्। अस्तु अस्तु। अद्य किञ्चित् मम पाठनं हाइब्रिड अस्ति। मम ऑनलाइन मध्ये अपि मम पुरतः अपि एकः श्रोतुमुपविष्टः अस्ति। तर्हि अद्यतनवर्गः ऑनलाइन ऑफलाइन उभयं चलति मम। राइट। इदानीम् अस्माकं कथा चलति। गतदिवसे वयम् एकां कथाम् अर्थम् उक्तवन्तः। सा कथा अस्ति मिथ्या विष्णुकौलिक कथा इति। मिथ्या विष्णुकौलिक कथा। मिथ्या विष्णुकौलिक कथायां कथमस्ति? कश्चन कौलिकः तन्तुवायः, तदनन्तरं तत्र कश्चन रथकारः, तयोः मैत्री, अत्यन्तमैत्री। तर्हि सः कुत्रचित् प्रवास यात्रा भवति, यात्रोत्सवः, तत्र गतवन्तौ। तत्र एकां राजकुमारीं दृष्ट्वा कामपरवशः कौलिकः तस्य मोहालस्य बोधशून्यः जातः। तर्हि तम् उत्थाप्य रथकारः पृच्छति मित्रं, किं जातं भवते इति। सः वदति, इदानीं मां मारयतु भवान्, माम् अग्निमध्ये स्थापयतु, इदानीम् अग्रे अहं जीवितुं न इच्छामि इति सः वदति। तर्हि एषः वदति, भवान् किमर्थम् एवं वदति? भवतः कापि इच्छा वा भवतु, तद् मह्यं सूचयतु, अहं तस्य परिहारं कर्तुं प्रयत्नं करिष्यामि इति। तर्हि सः किं वदति? न भवान् कर्तुं न शक्नोति, कोऽपि वा कर्तुं न शक्नोति इति सः वदति। तत्र एतत् श्रुत्वा रथकारः वदति, अस्तु नाम, यदि भवान् न जीवितुम् इच्छति, भवता सह अहमपि मरणं करिष्यामि, परन्तु भवान् विपुलं कार्यं वदतु, केन कारणेन भवान् दुःखितः इति। तर्हि सः उक्तवान्, एवमस्ति, मम तां राजकुमारीम् अहं मोहितवान्, तां राजकुमारीं प्राप्तुं तया सह जीवितुम् अहमिच्छामि, परन्तु तत्तु न सम्भवति, अहं जानामि। तेन कारणेन भवान् मां मारयतु, मम अग्निं ददातु, मह्यम् अग्निं ददातु इति वदति। मह्यम् अग्निं ददातु इत्युक्ते मम मरणं भवतु, भवान् अग्निदाहं करोतु इति वदति। तर्हि रथकारः वदति, अरे अरे, एतत्तु बहु लघुकार्यं, भवता राजकुमार्या सह समागमः करणीयः न, तत्तु अहं कारयिष्यामि इति रथकारः वदति। रथकारः किं वदति? सः यन्त्रादिकं निर्मातुं सः जानाति। सः किं करोति? एक गरुडस्य यन्त्रस्य निर्माणं करोति, तस्य पक्षः इत्यादिकं स्थापयति, कीलकेन तत् चलति, कीलकेन चालयति। यदा वयं चावी दत्वा एतद् भवति खलु, तदा कीलकेन, अनन्तरं विष्णोः हस्तद्वयं, शङ्खचक्रगदापद्मम् इत्यादिकं, किरीटकुण्डल इत्यादिकं सः निर्माणं कृत्वा कौलिकाय ददाति। अनन्तरं वदति, रात्रौ यदा राजकुमारी, तत्र 7-8 भवनमस्ति तेषां, यदा भवनस्य उपरि यदा भवति, तदा भवान् गरुडारूढः कथं तत्र प्रविशतु इति सर्वं वदति। एवमेवम् अनन्तरं भवान् चाडु उक्तिभिः किं करोतु इति, तया सह समागमं करोतु इति वदति। एषः कौलिकः अपि चटुलः, सः तदा वेशभूषादिकं कृत्वा रात्रौ सत्र राजकुमार्याः समीपं गत्वा सः सर्वम् एवमेव चाटु वचनानि उक्त्वा तां मोहयति। तर्हि सा वदति, भवान् मम मातापित्रा सह करोतु, तदनन्तरं विवाहं कारयामः। एषः वदति, तथा नास्ति, अहं मानवेन सह वार्तालापमेव न करोमि, यदि भवती न अङ्गीकरोति गान्धर्वविवाहं, तर्हि अहं भवतः परिवारं च भवत्याः भस्मसात् करोमि इति भीषयति। तर्हि केनापि प्रकारेण तेन सह समागमः भवति।
परन्तु तत्र ये कञ्चुकिनः भवन्ति, सेवकाः भवन्ति, राजकुमार्यां पुरुषसमागमस्य भावभेदान् दृष्ट्वा ते राजानं प्रति वदति, महाराजं वदति, अरे अत्र कोऽपि आगच्छति पुरुषः राजकुमार्याः भवनं प्रति इति वदति। महाराजः दुःखितः, सः पत्नीं पृच्छति, भवती एकवारं तया सह वार्तां करोतु इति। महाराणी राजकुमारीं प्रति पृच्छति, तर्हि सा वदति, सत्यमेव अस्ति, इदानीम् अत्र प्रतिदिनं महाविष्णुः इति कौलिकः आगच्छति, परन्तु सा वदति महाविष्णुः प्रतिदिनम् अत्र आगच्छति, महाविष्णुः मया सह गान्धर्वेण विधिना विवाहं कृतवान् अस्ति इति वदति। एतत् श्रुत्वा महाराणी महाराजं प्रति गत्वा वदति, अरे अरे अस्मत्पुत्र्याः एवं विवाहः जातः इति। तर्हि एतौ द्वौ तत्र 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 एवमस्ति, सः वदति वयमपि द्रष्टुमिच्छामः, तर्हि एषः वदति सः मानवान् न पश्यति इति वदति। तर्हि एतावत् उक्त्वा तर्हि भवन्तः एवं कुर्वन्तु, रात्रौ कुत्रचित् वातायने प्रतीक्षां करोतु, तत्र प्रतीक्षां करोति चेत् एवं भगवान् नारायणः तत्र आगमिष्यति, द्रष्टुं शक्नुवन्ति इति। तर्हि एषा किं करोति, एतौ द्वौ तत्र गत्वा, तदेव अन्तिमम् अस्माकम् अस्ति, ततस्तु रात्रौ इति तत्र अस्माकं विषयः आसीत्। ततस्तु रात्रौ इति वयं तत्र कृतवन्तः, तावत्पर्यन्तमस्मि, इतः अस्माकम् आरम्भः भवति। इतः एतावत्पर्यन्तं वयं दृष्टवन्तः। तत्र एवं ततस्तु रात्रौ निभृतः भूत्वा किं वदति, तत्र हर्षित ततस्तु रात्रौ निभृतो भूत्वा किं भवति, राज्ञी सहितः राजा वातायनस्थः किं करोति, वातायनस्थः गगनासक्तदृष्टिः तत्र यावत् तिष्ठति तावत् तस्मिन् समये गरुडारूढं तं शङ्खचक्रगदापद्म यथोपचिन्नायितं व्योम्नः अवतरन्तं नारायणम् अपश्यत् इति वयं तावत्पर्यन्तं दृष्टवन्तः। इत्युक्ते ते सर्वे तत्र एवं स्थितवन्तः, एतौ द्वौ तस्मिन् काले तत्र एषः कौलिकः कथमागतवान्, एषः कौलिकः तत्र एवं विष्णुरूपं धृत्वा तत्र आगत्य अवतीर्णः। कुत्र अवतीर्णः? राजकुमार्याः तस्य उपरि। तावत्पर्यन्तं वयं गतसप्ताहे दृष्टवन्तः। तदनन्तरं ततः सुधापूरप्लावितमिव आत्मानं मन्यमानः ताम् उवाच। राजा, अरे इदानीं सुधापूरप्लावितमिव, सुधा इत्युक्ते अमृत, अमृतप्रवाहः, सः अत्यन्तसन्तुष्टः जातः, अमृतप्रवाहेन प्लावितः। तदा कथं? यदा सुधापूरप्लावितमिव, सुधा इति अमृतं, सुधापूरं नाम अमृतस्य प्रवाहः, अमृतप्रवाहेण आप्लावितः, पूर्णरूपेण आप्लावितम् इति आत्मानम् अमन्यत। सः स्वयम् एवं चिन्तितवान्। तदनन्तरम् इवम् आत्मानं मन्यमानः सः किं कृतवान्? इदानीं मन्यमानः तामुवाच इत्युक्ते ताम् इति तस्य पत्नी महाराणी ताम् उवाच। प्रिये, किं वदति सः? प्रिये, नास्त्यन्यः धन्यतरः लोके मत्तः त्वत्तः च। अरे अस्माभ्यां विना अन्यो कोऽपि एतावत् भाग्यवन्तौ न। किमर्थं? तत्र पश्यतु, नास्ति अन्यः धन्यतरः लोके, एते सर्वे मूर्खाः। लोके मत्तः त्वत्तः च यत् प्रसूतिं नारायणो भजते। अरे स्वस्य अपत्यं नारायणः विवाहं कृतवान्, नारायणः भजते इति तत्र इतोपि कोऽपि धन्यतरः जनः अस्मिन् लोके एव नास्ति। किमर्थम्? अस्माकं सर्वे मनोरथाः इदानीं सिद्धाः। अधुना पश्यतु, तत्सिद्धाः अस्माकं सर्वे मनोरथाः। अरे जामाता भगवान् विष्णुः किं न भवति इति सः राजा चिन्तयति। पश्यतु,
तत्सिद्धाः सर्वे अस्माकं मनोरथाः। इदानीम् अस्माकं सर्वेपि मनोरथाः इदानीं सिद्धाः जाताः। तर्हि वदति अधुना जामातृप्रभावेण सकलामपि वसुमतीं वश्यां करिष्यामि। इदानीं जामातुः प्रभावेण अहं किं करोमि? इदानीं नारायणस्य प्रभावेण किं करिष्यामि? सम्पूर्णं भूमण्डलमेव अहम् इदानीं वशीकरोमि, वशं करिष्यामि। वश्यां करिष्यामि इत्युक्ते मम अधीनं करिष्यामि, वशीकरिष्यामि इत्यर्थः। इति तस्य मनोरथः। एवं तस्य मनोरथः। तर्हि अग्रे एतावदुक्तं पश्यतु, प्रस्तुतिं नारायणो भजते तत्सिद्धाः सर्वे अस्माकं मनोरथाः। जामातृप्रभावेण किं करिष्यामि? सकलामपि वसुमतीं भूमिं वसुन्धरां वश्यां करिष्यामि, अर्थात् मम वशीकरिष्यामि इति वदति। एवं निश्चित्य सर्वैः सीमाधिपैः सह मर्यादाव्यतिक्रममकरोत् इति। सः किं कृतवान् इत्युक्ते तत्र इदानीं सः किं कृतवान्? एकैकराज्यस्य सह तस्य किं भवति? तत्र पूर्वतनमर्यादा निश्चिता अस्ति। इदानीम् एषः अहङ्कारेण किं कृतवान्? सर्वैः सीमाधिपैः सह मर्यादाव्यतिक्रमं मर्यादा उल्लङ्घनं कुर्वन् अग्रे गतवान् सः। इत्युक्ते तत्र आक्रमणं कृतवान् सः। सर्वत्र गत्वा उल्लङ्घनं कृत्वा कृतसन्धेः भङ्गं कृतवान्, कृतस्य सन्धेः भङ्गं कृतवान्। ते च तं मर्यादाव्यतिक्रमेण वर्तमानम् आलोक्य सर्वे समेत्य तेन सह विग्रहं चक्रुः। किं कृतवन्तः? ते च राजानः अन्ये सीमाधिपाः मर्यादाव्यतिक्रमेण वर्तमानं तम् आलोक्य, अर्थात् एषः मर्यादाव्यतिक्रमणं कृतवान्। मर्यादाव्यतिक्रमणं नाम मर्यादा उल्लङ्घनं कृतवान्। तं दृष्ट्वा किं कृतं? पूर्वस्य कृतस्य सन्धेः व्यतिक्रमणं दृष्ट्वा ये समेत्य तेन सह विग्रहं चक्रुः। ते सर्वे मिलित्वा इदानीम् एतेन सह किं कृतवन्तः? युद्धम् आरब्धवन्तः। युद्धं कर्तुम् आगताः। एषः चिन्तितवान् स्वयं, किं भगवान् महाविष्णुः अस्ति खलु जामाता, तर्हि किं न भविष्यति इति कृत्वा कौलिकः अस्ति महाविष्णुः, कौलिकः किं कर्तुं शक्नोति? तर्हि तम् एवं विचिन्त्य सः अग्रे गच्छति। तर्हि यत्रान्तरे स राजा देवीमुखेन तां दुहितरम् उवाच। इदानीं किम् उक्तवान्? देवीमुखेनैव तस्य कम्युनिकेशन् भवति। इत्युक्ते तेन देवीमुखेन मातृमुखेन दुहितरम् उवाच। किं? सः देवीमुखेन तां दुहितरम् उवाच, पुत्रीम् उवाच। किं? पुत्री, त्वयि दुहितरि वर्तमानायां नारायणे भगवति जामातरि स्थिते तत् किम् एवं युज्यते यत् सर्वे पार्थिवाः मया सह विग्रहं कुर्वन्ति? स वदति, अरे त्वयि दुहितरि वर्तमानायां, सति सप्तमी प्रयोगः, भवती यदा मम पुत्री सति तदा दुहितरि पुत्र्यां सति वर्तमानायां सति नारायणे मम जामातरि स्थिते सति, नारायणः भगवान् नारायणः विष्णुः मम जामातरि स्थितः, तर्हि एवं भवति। तर्हि तत् किमेवं युज्यते यत् सर्वे पार्थिवाः मया सह विग्रहं कुर्वन्ति? अरे एते सर्वे पार्थिवाः कथं मया सह युद्धं कर्तुं धैर्यं तेषां कथम् एवं विग्रहं कुर्वन्ति, युद्धं कुर्वन्ति इति। ततः तया सः कौलिकः रात्रौ सविनयम् अभिहितः। यदा पूर्वं कौलिकः रात्रौ आगतः महाविष्णुरूपधारी, तर्हि तत्र गत्वा ततः तया स कौलिकः रात्रौ सविनयम् अभिहितः। बहु विनयेन सः तत्र गत्वा विनयेन सा एवम् उक्तवती, भगवन् त्वयि जामातरि स्थिते मम तातः यत् शत्रुभिः परिभूयते तन्न युक्तम्। एषा किं वदति? तत्र तं किं वदति? अरे पश्यतु, भवान् जामाता अस्ति, तत्र भवान् जामातरि भवता जामातरि स्थिते किम् एवमस्ति? यदा त्वयि जामातरि स्थिते मम तातः मम पिता यत् शत्रुभिः परिभूयते, इदानीं पूर्णं वलयितः अस्ति सः शत्रुभिः, तन्न युक्तं। तत् प्रसादं कृत्वा सर्वान् तान् शत्रून् व्यापादय,
अरे मम पितुः सर्वान् शत्रूनपि भवान् इदानीं गत्वा शीघ्रं नाशं करोतु व्यापादय इति वदति। कौलिकः किं जानाति? तन्दुवाय कार्यं जानाति। सः किं युद्धं जानाति वा? किमपि न जानाति। तं वदति। कौलिकः आह। किम् उक्तवान् कौलिकः? कौलिकः उक्तवान् सः अपि किञ्चित् नवनीतं स्थापयति। पश्यतु, सुभगे सुन्दरी कियन्मात्रा स्त्रियते तव पितुः शत्रवः इति पृच्छति सः। अर्थात् तत्र भवत्याः पितुः शत्रवः कति सन्ति, कियदस्ति इति पृच्छति। तत्र सः वदति, सुभगे कियन्मात्राः तु एते तव पितुः शत्रवः, तद्विश्वस्ता भव। अर्थात् तत्र वदति तत्र एवम् अस्ति, तत्र एवं करणीयम् इति वदति सः। तद्विश्वस्ताः अहं पश्यामि, इदानीं पश्यतु कियदस्ति, अहं किं करिष्यामि इति। क्षणेनापि सुदर्शनचक्रेण सर्वान् तिलशः खण्डयिष्यामि इति वदति सः। कियदस्ति भवतां पितुः शत्रवः, तद्विश्वस्ता भव, भवती मयि विश्वासं स्थापयतु। किं करिष्यामि अहं? क्षणेनापि सुदर्शनचक्रेण अहं किं करिष्यामि? सर्वान् तिलशः घण्टयामि इति। तिलशः अर्थात् अत्यन्त लघु लघु खण्डनं, लघु लघु रूपेण तिलशः इव, तिल इव सर्वेषां खण्डनं करिष्यामि इति वदति। बहु वदति सः। परन्तु किं जातं? गच्छता कालेन, तत्र कालः अग्रे गतः, गच्छता कालेन सर्वदिशं शत्रुभिः उद्वास्य किं जातं? सः राजा प्राकारशेषः कृतः। प्राकारशेषः कृतः इत्युक्ते किं जातम् इत्युक्ते केवलम् इदानीं दुर्गमात्रम् अस्ति तस्य हस्ते, अन्य सर्वं गतं। तया स तत्र किं गच्छता कालेन, कालः अग्रे गतः, कश्चित् दिनैः एव किं जातं? सर्वदेशं तस्य पूर्णं सर्वदिशम् अर्थात् सर्वप्रदेशः अपि शत्रुभिः किं कृतम्? उद्धास्य अर्थात् आक्रम्य वशीकृतवन्तः। एषः तु इदानीं महाराजस्य समीपं किमस्ति? केवलं दुर्गमात्रम् अस्ति, तस्य केवलं निवासस्थानम् अवशिष्टमस्ति। तथापि वासुदेवरूपधरं कौलिकमजानन् राजा नित्यमेव विशेषतः कर्पूरागरुकस्तूरिकादि विशेष नाना प्रकार वस्त्र पुष्प भक्ष्य पेयाश्च प्रेषयन् दुहितृमुखेन तमूचे। इदानीं सः किं कृतवान्? किञ्चित् तथापि वासुदेवरूपधरं कौलिकम् अजानन्। सः न जानाति खलु कौलिकः कः इति, अस्ति इति न जानन्। अर्थात् जामाता वस्तुतः विष्णुरूपधरः कौलिकः अस्ति इति न जानन्। न ज्ञात्वा राजा किं करोति? नित्यमेव प्रतिदिनं तस्मै कौलिकाय किं करोति? कर्पूर अगरु कस्तूरिकादि परिमल द्रव्याणि प्रशयति। तत्र किं प्रेषयति? प्रतिदिनं कर्पूर अगरु कस्तूरिकादि परिमल विशेषान् नाना प्रकार वस्त्र परिमल विशेषान् नाना प्रकार वस्त्र पुष्प भक्ष्योपेयाञ्च प्रेषयन् दुहितृमुखेन तमूचे। यत् सर्वं प्रेषितवान् सः। किं प्रेषयति? तत्र परिमलद्रव्याणि प्रेषयति, सुगन्धवस्तूनि, तदनन्तरं नानाविधानि वस्त्राणि ददाति, पुष्पाणि ददाति, भक्ष्याणि पानीयानि च ददाति। अनन्तरं पुत्रीमुखेन जामात्रे सन्देशं ददाति। किं सन्देशं प्रेषयति इति पश्यामः। भगवन् प्रभाते नूनं स्थानभङ्गः भविष्यति। हे भगवन्, श्वः प्रातःकाले मम स्थानभङ्गं तु भवत्येव। इदानीं शत्रवः तावत्पर्यन्तं समीपम् इदानीम् आगताः सन्ति। यतः यवसेन्दनक्षयः सञ्जातः इति तत्र वदति। इत्युक्ते तत्र एवमस्ति, प्रातःकाले एवं भवति। इदानीं किं भवति? यवसेन्दनक्षयः सञ्जातः। यवसेन्दनक्षयः इत्युक्ते तत्र एकः प्रयोगः अस्ति। तत्र सङ्गृहीत सर्ववस्तूनि इदानीं समाप्तानि भवन्ति इत्यर्थः। यवसेन्धन इति तत्र प्रयोगः। यवसेन्धनक्षयः सञ्जातः इत्युक्ते तत्र किमस्ति? खासकाष्ठादि सकलमपि उपकरणम् इदानीं समाप्तमस्ति इत्यर्थः।
अर्थात् यदा राजा सर्वं समाहृत्य स्थापयति खलु तत्सर्वम् इदानीं समाप्तिप्रायः जातः। अर्थात् न भोजनार्थं किमपि अस्ति न किमपि कर्तुं राजभवने तत्र किमपि नास्ति, सर्वं समाप्तम् अस्ति। तदा सर्वेपि जनाः प्रहारैः जर्जरितदेहः संवृत्तः। किं वदति इदानीं सर्वेपि शत्रवः अत्र आगत्य अस्मान् जनान् सम्यक् मारितवन्तः। इदानीं सर्वे जनाः प्रहारैः इदानीं किमस्ति जर्जरितदेहः अर्थात् पूर्णशरीरं सर्वेषाम् इदानीं पूर्णरूपेण जर्जरितमस्ति। जर्जरितम् इति वदति तत्र विशीर्णाः शरीरं पूर्णं विशीर्णः अस्ति। जर्जरितदेहः संवृत्तः योद्धुम् अक्षमः। इदानीं ते युद्धं कर्तुं न शक्नुवन्ति, योद्धुं ते अक्षमाः सन्ति। अक्षमः प्रचुरः मृतश्च। अरे बहवः मृताः च। ये अवशिष्टाः सन्ति ते विशीर्णशरीराः, बहवः तु मृताः। तदेवं ज्ञात्वा अत्र काले यदुचितं भवति तद्विधेयम् इति। अर्थात् एतत् ज्ञात्वा इदानीं यदुचितमस्ति अर्थात् यद् योग्यं करणीयमस्ति भवान् इदानीं कर्तुं शक्नोति इति पुत्रीद्वारा वाचयति राजा। कं महाविष्णुरूपधारिणं कौलिकम् इति अस्ति। तच्छ्रुत्वा इदानीं तच्छ्रुत्वा तत्र पश्यतु तच्छ्रुत्वा इतः तच्छ्रुत्वा कौलिकः अपि अचिन्तयत्। अरे इदानीं किं करणीयं भवति? इदानीं कौलिकस्य इदानीम् अन्तिमकालः आगतः इति सः ज्ञातवान्। कारण इदानीं किमपि तु करणीयमेव भवति। सः वदति तच्छ्रुत्वा कौलिकः अपि अचिन्तयत्। किं कौलिकः अचिन्तयत् इति? स्थानभङ्गे जाते मम अनया सह वियोगः भविष्यति। इदानीं पश्यतु स्थानभङ्गे जाते अर्थात् अनया सह वियोगः भवति। अनया सह वियोगः अर्थात् इदानीं यदा अत्र किमस्ति इदानीं स्थानभङ्गः किमपि न श्रूयते वा? No. कनेक्टिविटी इश्यू अस्ति इति मन्ये।
कापि समस्या अस्ति वा? सर नास्ति अत्र। मम ध्वनिः श्रूयते न? आम्। अस्तु, अत्र काचित् समस्या अस्ति, लघुग्रामः, अत्र इंटरनेट कनेक्टिविटी इति किञ्चित् समस्या अस्ति। अस्तु, अहं पश्यामि, प्रयत्नं करोमि अग्रे। अस्तु, वयम् अग्रे गच्छामः, क्षम्यताम्। तत्र तर्हि कौलिकः किं चिन्तयति? कौलिकः चिन्तयति इदानीम् अहं गरुडस्य उपरि एकवारं प्रदक्षिणं कृत्वा सर्वान् दर्शयामि, कदाचित् जनाः भीताः भवन्ति, भीताः भूत्वा मां विष्णुम् इति विचिन्त्य जनाः सम्भ्रान्ताः भवन्ति, तदा मम श्वशुरस्य सैनिकाः तान् सुखेन संहर्तुं शक्नुवन्ति इति, अर्थात् तान् यदि मारयितुं शक्नुवन्ति इति चिन्तयति। परन्तु इदानीं तदेव सः अनन्तरं वदति, स्वयं वदति, अथ अनन्तरं वदति सः उक्तं च तत्र एवमस्ति सः तदर्थम् एकं श्लोकं वदति सः, उक्तं च निर्विषेणापि सर्पेण कर्तव्या महती फटा, विषं भवतु मा भूयात् फटाटोपो भयङ्करः इति प्रसिद्धः श्लोकः एषः। निर्विषेणापि सर्पेण किं करणीयं? कर्तव्या महती फटा, अर्थात् एवमस्ति, विषं नास्ति चेदपि किं करणीयमस्ति? सम्यक् भणं दर्शनीयमस्ति। विषं नास्ति चेदपि सम्यक् भणं दर्शनीयं। तेन किं भवति? तद् दृष्ट्वा जनाः भीताः भवन्ति। तदेव वदति, निर्विषेणापि सर्पेण किं करणीयं भवति? कर्तव्या महती फटा, महती फटा कर्तव्या। महती फटा कर्तव्या इत्युक्ते किमस्ति? अर्थात् किं तस्य एतद् दर्शनीयमस्ति। अनन्तरं किमस्ति? तत्र अग्रे वदति, विषं भवतु वा नास्तु, विषं भवतु वा भूयात् फटाटोपो भयङ्करः, विषं भवतु वा भूयात् फटाटोपो भयङ्करः। अर्थात् विषं नास्ति चेत् अस्ति चेत् इति विषयः नास्ति, परन्तु फटाटोपः यदि क्रियते कदाचित् जनाः भीताः भवन्ति। एकः सर्पः, तस्य विषमस्ति वा न वा इति वयं न जानीमः, परन्तु यदि सः भणं दर्शयति वयं भीताः भवेम। एवमेवं सः चिन्तयति, तदेव निर्विषेणापि सर्पेण कर्तव्या महती फटा, विषं भवतु वा अस्तु फटाटोपो भयङ्करः इति अस्ति। अथ यदि मम तत्र किमस्ति? स्थानार्थमुद्यतस्य मृत्युर्भविष्यति तदपि सुन्दरं। यदि मम स्थानार्थम्, अर्थात् इदानीम् अहम् अग्रे मम स्थानार्थं स्थित्यै अहं यदि उद्यतस्य मृत्युः भवति तदपि सुन्दरमस्ति। तस्मिन् विषये सः वदति, किं वदति? गवामर्थे ब्राह्मणार्थे स्वाम्यर्थे स्त्रीकृते अथवा स्थानार्थे यस्त्यजेत् प्राणान् तस्य लोका सनातनाः। पश्यतु, अत्र सर्वे पात्राणि स्वस्व अनुकूलं श्लोकान् वदन्ति, अर्थात् ते प्रमाणम् उद्धरन्ति। तत्र किं वदति?
दुर्गरक्षणार्थं प्रयतमानस्य मम मरणं भवति चेदपि किं तत्र दोषः नास्ति। किमर्थं वदति सः वदति तत्र एवमस्ति यदा गवामर्थे गवां निमित्तं ब्राह्मणार्थे ब्राह्मणानां निमित्तं तदनन्तरं पुनः किमस्ति तत्र स्वामिकार्यनिमित्तम् इति वदति। स्वाम्यर्थे स्वामिकार्यनिमित्तं स्त्री कृते स्त्रियः रक्षणार्थं तदनन्तरं पुनः किमस्ति अथवा स्थानार्थे स्वस्य दुर्गस्य रक्षणार्थं वा यः प्राणान् परित्यजति ते किं भवन्ति ते सनातनाः भवन्ति ते अक्षयाः भवन्ति लोके तेषां नित्यं तेषां सनातनत्वं भवति इति वदति। तदेव गवामर्थे ब्राह्मणार्थे स्वाम्यर्थे स्त्री कृते अथवा स्थानार्थे यस्त्यजेत् प्राणान् लोका तस्य लोका सनातनाः। तदनन्तरम् इतोपि वर्तते सः किमस्ति चन्द्रे मण्डलसंस्थे विगृह्यते राहुणा दिनाधीशः शरणागतेन सार्थं विबदपि तेजस्विनां श्लाघ्या इति अस्ति। किमस्ति चन्द्रे मण्डलसंस्थे विगृह्यते राहुणा दिनाधीशः शरणागतेन सार्धं विबदपि तेजस्विनां श्लाघ्या इति अस्ति। यदा अमावास्यां किं करोति चन्द्रः स्वस्य मण्डलम् आश्रितवान् भवति। अमावास्यां चन्द्रः स्वस्य मण्डलम् आश्रयति। तत्र किं करोति सूर्यः राहुणा सह युद्धं कुर्वन् भवति। एकत्र सूर्यः राहुणा सह युद्धं कुर्वन् भवति। चन्द्रः तत्र शरणागतः भवति। सूर्यः राहुणा सह युद्धं कुर्वन् भवति। तस्य किमस्ति शरणागतरक्षणाय महात्मनः विपदं प्राप्नुवन्ति चेदपि तस्लाघ्यः इत्युक्ते शरणागतः भवति यः कोऽपि तस्य रक्षणाय महात्मानः विपदं प्राप्नुवन्ति चेदपि अर्थात् दुःखं प्राप्नुवन्ति आपत्तिं प्राप्नुवन्ति चेदपि तत्श्लाघ्यमेव इति सः बहु बहु फिलोसफी वदति तत्त्वचिन्तां दर्शयति। कः कौलिकः अग्रे गच्छामः। कौलिकः बहु तत्त्वज्ञानं दर्शयति इति कृत्वा एवं निश्चित्य प्रत्यूषे दन्तधावनं कृत्वा तां प्रोवाच। प्रातःकाले कौलिकः उत्थितवान् दन्तधावनादिकं कृतवान् अनन्तरं पत्नीम् उक्तवान् राजकुमारीम् उक्तवान् सुभगे समस्तैः शत्रुभिः हतैः अन्नं पानं च आस्वादयिष्यामि। सः प्रतिज्ञां करोति तस्याः पुरतः। इतः परं सर्वान् शत्रून् नाशयित्वा एव अहम् इदानीम् अन्नपानं करिष्यामि इति। अर्थात् निश्चयेन अहं सर्वान् शत्रुभिः हतैः कीदृश समस्तैः शत्रुभिः हतैः अन्नं पानं च आस्वादयिष्यामि। किं बहुना त्वया सह सङ्गमं ततः करिष्यामि। इतः परं भवत्या सह मम समागमः अपि तदनन्तरमेव भवति इति दृढप्रतिज्ञां करोति। परं वाच्यः त्वया आत्मपिता किं यत् प्रभाते सैन्येन सह नगरात् निष्क्रम्य योद्धव्यम् इति। तर्हि सा वदति इदानीं भवती गत्वा भवत्याः पितरं वदतु अद्य पूर्णसैन्यं स्वीकृत्य नगरात् किञ्चित् दूरं गत्वा तत्र युद्धं करोतु इति। नगराधिक्रम्य योद्धव्यम् इति। नगरात् निष्क्रम्य योद्धव्यम्। अहं च आकाशस्थितः एव कौलिकः वदति अहम् आकाशस्थितः किं करिष्यामि सर्वान् तन्निस्तेजसः करिष्यामि। सर्वेषां तेजः एव अहं नाशयिष्यामि। सर्वान् निस्तेजसः करिष्यामि इति वदति सः। निस्तेजसः करिष्यामि इत्युक्ते निष्प्रभाः करिष्यामि इति। निस्तेजाः इत्युक्ते निष्प्रभाः करिष्यामि इति। पश्चात् सुखेन भवता हन्तव्याः। अर्थात् अनन्तरं भवान् तान् सर्वान् एवम् अहं प्रथमं गत्वा निष्प्रभान् करिष्यामि तदा भवान् कष्टेन विना तेषां हननं तान् मारयतु अथवा तेषां हननं करोतु इति। तर्हि यदि पुनरहं तान् स्वयमेव सूदयामि तत् तेषां पापात्मानां वैकुण्ठे एषः बहु चटुलः वदति। एषः वदति यदि मम हस्तेन तेषां मरणं भवति चेत् तेषां वैकुण्ठगतिः भवति। तर्हि मरणं तु भवत्याः पितुः हस्तेनैव भवतु। अरे एषः तु युद्धं कर्तुमेव न जानाति। परन्तु सः किं वदति इदानीं अहं विष्णुः अस्मि खलु
मम हस्तेन यदि मरणं भवति तर्हि तेषां सर्वेषां शत्रूणां वैकुण्ठीया गतिः भवति इत्युक्ते वैकुण्ठप्राप्तिः भवति तेन कारणेन भवत्याः पिता एव सर्वान् मारयतु इति वदति तर्हि वदति पश्चात् तत्र यदि पुनरहं तान् किं करोति चेत् तान् स्वयमेव सूदयामि स्वयमेव यदि अहं मारयामि तत्र सूदयामि तत् तेषां पापात्मानां ते सर्वे पापिनः ते सर्वे किं भवन्ति तेषां वैकुण्ठीया गतिः भवति तेषां वैकुण्ठप्राप्तिः भवति तस्मात् ते तथा कर्तव्या यथा पलायन्तः हन्यमानाः स्वर्गं न गच्छन्ति तस्मात् एवं करणीयं तेषां ते सर्वे भीताः पलायनं कुर्वन्ति पलायनकरणकाले यदि मारयन्ति तेषां वीरस्वर्गं तु न भवन्ति तेन कारणेन एषः वदति तस्मात् ते यथा कर्तव्या यदा पलायन्तः हन्यमानाः ते यदा पलायनं कुर्वन्ति तदा तेषाम् हननं करणीयं पलायन्तः हन्यमानाः स्वर्गं न गच्छन्ति ये युद्धे पलायनं कुर्वन्ति तेषां मरणं भवति चेत् तेषां स्वर्गप्राप्तिः न भवति इति उक्तवान् सापि तदाकर्ण्य पितुः समीपं गत्वा सर्वं वृत्तान्तं निवेदयत् तत्र गत्वा सा सर्वम् उक्तवती राजापि तस्याः वाक्यं श्रद्धानः प्रत्यूषे समुत्थाय सुसन्नद्धसैन्यः युद्धार्थं निश्चक्राम यदा युद्धाय प्रस्थितः तत्र एवमस्ति प्रत्यूषे एव उत्थाय सुसन्नद्धसैन्यः पूर्णसन्नद्धसैन्येन सह युद्धार्थं निश्चक्राम निर्गतवान् इत्यर्थः कौलिकोऽपि मरणे कृतनिश्चयः कौलिकः अपि किं निश्चयं कृतवान् अद्य तु तस्य मरणमेव अस्ति इति कौलिकः अपि मरणे कृतनिश्चयः चक्रपाणिः गगनगतिः गरुडारूढः युद्धाय प्रस्थितः सोऽपि तस्य कीलकयन्त्र गरुडः अस्ति खलु तस्य उपरि उपविश्य मरणे कृतनिश्चयः सः अद्य तु तस्य मरणं निश्चेतम् इति मरणे निश्चयं कृत्वा चक्रपाणिः गगनगतिः गरुडारूढः युद्धाय प्रस्थितः कौलिकः पश्यतु कथं भाग्यं परिवर्तते इति अत्रान्तरे किं जातम् अत्रान्तरे भगवता नारायणेन अतीत अनागत वर्तमानवेदिना नारायणः भगवान् विष्णुः कीदृशः सः अतीतमपि जानाति अनागतमपि जानाति वर्तमानमपि जानाति सः त्रिकालज्ञानी अस्ति भगवान् नारायणः विष्णुः साक्षात् नारायणः कौलिकः न अत्रान्तरे भगवता नारायणेन अतीत अनागत वर्तमानवेदिना वर्तमानवेदी अस्ति सः ज्ञानी अस्ति सः स्मृतमात्रः वैनतेयः सम्प्राप्तः सः वैनतेयस्य गरुडस्य ओरिजिनल गरुडः तस्य स्मरणं कृतवान् तदा सः आगतः विहस्य प्रोक्तः तं गरुडमुद्दिश्य हसित्वा सः एवम् उक्तवान् सः सर्वं ज्ञातवान् तस्य रूपधारणं कृत्वा कश्चन लोके भ्रमति इति सः ज्ञातवान् साक्षात् भगवान् विष्णुः तर्हि सः वदति गरुडमुद्दिश्य भो गरुत्मन् जानासि त्वं यन् मम रूपेण कौलिकः दारुमय गरुडे समारूढः राजकन्यां कामयते इति सः विष्णुः एतं गरुडं वदति पश्यतु भवान् जानाति वा लोके किं चलति इति कश्चन कौलिकः मम रूपेण दारुमय गरुडे दारुमय काष्ठेन निर्मिते गरुडे समारूढः राजकन्यां समागमं करोति राजकन्यां कामयते इति तर्हि गरुडः वदति सोऽब्रवीद्देव सर्वं ज्ञायते तच्चेष्टितं तत् किं कुर्मः साम्प्रतम् इति गरुडः वदति अरे अहमपि जानामि सर्वं ज्ञायते तच्चेष्टितं तस्य सर्वाः चेष्टाः अहमपि जानामि परन्तु वयं किं कर्तुं शक्नुमः इति कः वदति एषः वदति एतस्य गरुडः वदति तर्हि विष्णुः इदानीं किं विष्णुः सङ्कटे पतितः विष्णोः सङ्कटम् आपन्नं कीदृशं सङ्कटम् आपन्नं तत् पश्यामः वयं विष्णुः वदति श्रीभगवान् आह किं वदति अद्य कौलिको मरणे कृतनिश्चयः विहितनियमः युद्धार्थं निर्गतः इदानीं किं जातमस्ति कौलिकः तु मरणे कृतनिश्चयः तस्य मरणं निश्चयम् इति निश्चित्य विहितनियमः अर्थात् एतत् सर्वं
कृत्वा किं विहितनियमः इत्युक्ते तत्र एवमस्ति किं वदामः कौलिकामक विहितनियमः नाम किं वदामः तस्य अर्थात् सर्वं निश्चयं कृत्वा इत्यर्थम् अर्थात् सर्वनियममपि कृत्वा इत्यर्थः अर्थात् पूर्णं विहितनियमः अर्थात् नियमानुसारं सः नियममपि कृत्वा निश्चयं कृत्वा नियममपि कृत्वा युद्धार्थं प्रस्थितः तर्हि किमस्ति इदानीं सः नूनं प्रधानक्षत्रियशराघतः निधनमेष्यति तस्य तु निश्चयेन अद्य मरणं भवति यः कोऽपि वा प्रधानक्षत्रियः तत्र निश्चयेन कः मुख्यक्षत्रियाणां शरैः शराहतः निधनं भविष्यति तस्य तु मरणं निश्चितमेव अस्ति अद्य कस्य कौलिकस्य तु आरम्भे एव यदा फस्ट् बॉल् मध्ये एव तस्य विकेट् गच्छति इतोपि अग्रे सः न गच्छति एव कारणं सः किमपि न जानाति सः किं युद्धं जानाति सः किमपि न जानाति सः तन्तुवायः तर्हि तस्य गतमेव अद्य निधनमेष्यति तर्हि तस्मिन् हते इदानीं समस्या का इत्युक्ते यथा तस्य मरणं भवति तस्मिन् हते सर्वो जनः वदिष्यति यत् प्रभूतक्षत्रियैः मिलित्वा वासुदेवः गरुडस्य निपातितः इति जनाः अन्ते किं वदन्ति बहवः जनाः सैनिकाः मिलित्वा साक्षात् भगवन्तं महाविष्णुं गरुडं च पातितवन्तः इति अर्थात् तेन किं भवति ततः परं लोकः अयम् आवयोः पूजां न करिष्यति विष्णुः एव स्वयं सङ्कटे पतितः इतः परं तु जनाः अस्माकं पूजां न करिष्यति किमर्थम् अस्माकं शक्तिरेव नास्ति सर्वे क्षत्रियाः सेनानिनः मिलित्वा भगवन्तं विष्णुं गरुडं च अतः पातितवन्तः इति भवति तर्हि पुनः अग्रे कः पूजां करोति अस्माकं ततः किं करणीयं त्वं द्रुततरं दारुमय गरुडे संक्रमणं कुरु इति वदति अर्थात् भगवान् विष्णुः भीतः इदानीं विष्णुः वदति एवं करोतु गरुडम् उद्दिश्य भवान् इदानीम् एवं करोतु तत्र गत्वा दारुमय गरुडः अस्ति खलु तस्मिन् गरुडे संक्रमणं कुरु इति वदति अर्थात् तत्र गत्वा तस्य उपरि आत्मप्रवेशं करोतु इति चक्रं चक्रे प्रविशतु अर्थात् महाविष्णोः चक्रम् अस्ति तत् तस्य चक्रे प्रविशतु अहमपि कौलिकशरीरे प्रवेशं करिष्यामि स्वयं महाविष्णुः किं वदति इदानीम् अहं तत्र गत्वा साक्षात् कौलिकस्य शरीरे प्रवेशं करिष्यामि येन सः शत्रून् व्यापादयति तर्हि एतेन कारणेन सः किं करोति सर्वान् शत्रून् नाशयति इति वदति ततश्च शत्रुवधात् आवयोः माहात्म्यवृद्धिः स्यात् तेन किं भवति शत्रुवधेन लोके जनाः सर्वे वदन्ति किं महाविष्णुः आगत्य शत्रून् व्यापादितवान् विष्णुः शत्रून् व्यापादितवान् तेन अस्माकं माहात्म्यवृद्धिः भवति इति विष्णुः चिन्तयति अथ गरुडे तथेति प्रतिपन्ने अग्रे गच्छति श्री भगवन्नारायणः तच्छरीरे संक्रमणम् अकरोत् किं कृतवान् इदानीम् अथ गरुडे तथेति प्रतिपन्ने इदानीम् अस्तु तदा भवतु इति यदा गरुडः उक्तवान् तदा गरुडः तथा इत्युक्ते श्रीमन्नारायणः तच्छरीरे संक्रमणम् अकरोत् कस्य शरीरे कौलिकस्य शरीरे साक्षात् विष्णुः कौलिकस्य शरीरं प्रविष्टः ततः भगवन्माहात्म्येन गगनस्थः सः कौलिकः शङ्ख चक्र गदा चापचिह्नितः क्षणादेव लीलया इव समस्तानपि प्रधानक्षत्रियान् निस्तेजसः चकार पश्यतु सः किं कृतवान् इदानीं विष्णुः अस्ति उपरि विष्णुः अस्ति तर्हि किं कृतवान् भगवन्माहात्म्येन भगवतः माहात्म्येन किं जातं तत्र गगनस्थः सः कौलिकः शङ्ख चक्र गदा चापचिह्नितः सर्वचिह्नये सः किं क्षणादेव लीलया इव विष्णोः कृते एषा लघु अल्पा लीलया इव समस्तानपि प्रधानक्षत्रियान् निस्तेजश्चकार निष्प्रभान् कृतवन्तः इत्यर्थः तत्र किम् अभवत् तत्र सर्वान् अपि क्षत्रिय राजान् तेजोविरहितान् कृतवन्तः निष्प्रभाः जाताः ते सर्वे ततः तेन राज्ञा स्वसैन्यपरिवृतेन जिता निहताश्च ते सर्वे शत्रवः
इदानीं राजा किं कृतवान् राज्ञा स्वसैन्यपरिवृतेन यदा सः उक्तवान् आसीत् खलु विष्णुः पूर्वमेव कौलिकः अहं न मारयामि भवान् एव मारयतु इति अहं मारयामि चेत् सर्वेषां स्वर्गप्राप्तिः भवति इति तेन कारणेन अहं न मारयामि इति तर्हि एवमेव तत्र राजा गत्वा सर्वान् मारितवान् महाराजः तदनन्तरं जातश्च लोकमध्ये प्रवादः यथा अनेन विष्णुजामातृप्रभावेण सर्वे शत्रवः निहताः इति अरे विष्णुजामातृप्रभावेण एतस्य महाराजस्य जामाता विष्णुः तस्य प्रभावेण सर्वे शत्रवः निहताः इति लोके एवं प्रचारः जातः इति कौलिकोऽपि तान् हतान् दृष्ट्वा कौलिकः किमपि न जानाति तस्य किं जातमित्येव सः न जानाति तस्य शरीरे महाविष्णोः आवेशः जातः सः वस्तुतः किमपि न जानाति सः चिन्तितवान् तान् हतान् दृष्ट्वा प्रमुदितमनः गगनाद् अवतीर्णः सन् यावत् राजा अमात्य पौरलोकान् तं नगरवास्तव्यं कौलिकं पश्यन्ति सः ततः अवतीर्णः तर्हि ते सर्वे मिलित्वा अमात्य पौरलोकाः तं नगरवास्तव्यं कौलिकं पश्यन्ति तथा सः अवतीर्णः सर्वे ज्ञातवन्तः एषः कौलिकः तर्हि सः नगरवास्तव्यं सः नगरे वसति खलु कौलिकः रात्रौ आगच्छति गच्छति इति जनाः न जानन्ति परन्तु इदानीं तु दिनकालः दिने सः अवतीर्णः अतः तर्हि सर्वे ज्ञातवन्तः किं राजा अमात्य पौरलोकाः तं नगरवास्तव्यं कौलिकं पश्यन्ति नगरे नगरवासी अस्ति सः तं पश्यन्ति तर्हि पृष्टवन्तः ततः पृष्ट किमेतत् तत्र किं चलति किमेतत् ततः सोऽपि मूलादारभ्य सर्वं प्राग्वृत्तान्तं निवेदयत् सः उक्तवान् एवमेवं जातं सः पूर्वतनकथा अहं कौलिकः एवमेवं रूपधारणं कृत्वा आगतवान् इति सर्वं वृत्तान्तं सः श्रावितवान् सर्ववृत्तान्तं सः श्रावितवान् ततश्च कौलिकसाहसानुरञ्जितमनसा शत्रुवधाद् अवाप्ततेजसा राज्ञा स राजकन्या सकलजनप्रत्यक्षं विवाहविधिना तस्मै समर्पिता देशश्च प्रदत्तः इति पश्यतु कौलिकस्य भाग्यं पश्यतु किमपि वा भवतु कौलिकः तस्य साहसं दृष्ट्वा कौलिकस्य साहसं दृष्ट्वा अनुरञ्जितमनसा बहु अनुकूलमनसा किं कृतवान् सन्तुष्टः जातः शत्रुवधात् अवाप्ततेजसा राज्ञा इदानीं पूर्णं तेजः पुनरागतम् इदानीं राजापि बहु शक्तिमान् अभवत् तेन राजकन्या सकलजनप्रत्यक्षं सर्वेषां पुरतः विवाहविधिमनुसारं तस्मै समर्पिता कस्मै कौलिकाय देशश्च प्रदत्तः इदानीं राज्यमपि प्राप्तवान् राजकुमारीमपि प्राप्तवान् सः कः कौलिकः भाग्यवशात् तर्हि एवमस्ति कौलिकोऽपि तया सार्धं पञ्चप्रकारं जीवलोकसारं विषयसुखम् अनुभवन् कालं विनाय इति तत्र एवमस्ति कौलिकोऽपि तथा सार्धं पञ्चप्रकारं जीवलोकसारं विषयसुखम् अनुभवन् इति पञ्चप्रकारम् इत्युक्ते तत्र पञ्चेन्द्रियाणां तत्र एवमस्ति पञ्चप्रकारक सुखं पञ्चेन्द्रियग्राह्यान् सर्वानपि विषयभोगान् अनुभूय एवं अनुभवन् कालं विनाय अर्थात् कालं यापितवान् तदेव वदति यदि भवन्तः दम्भं करोति चेदपि यदि सुप्रयुक्तं करोति मायाजालं करोति अथवा किमपि करोति प्रयोगं परन्तु यदि सुप्रयुक्तं करोति तदपि फलवत् भवति इति कर्णकः पूर्वमुक्तवान् तदेव तस्य कथायाः तत्र सारः तत्र एवमस्ति तत्र पश्यतु कथायाः आरम्भे तत्र वयम् एतं श्लोकं दृष्टवन्तः तत्र का कथा अस्ति तत्र आरम्भश्लोकं वयं पश्यामः एकवारं सः किम् उक्तवान् सुप्रयुक्तस्य दम्भस्य ब्रह्माप्यन्तं न गच्छति कौलिको विष्णुरूपेण राजकन्यां निषेवते इति अस्ति तत्र सुप्रयुक्तस्य दम्भस्य ब्रह्माप्यन्तं न गच्छति कौलिको विष्णुरूपेण
राजकन्यां निषेवते इति अस्ति। एषः श्लोकः, तत्र एषा कथा अत्र जाता। कर्णकदमनकयोः मध्ये चर्चा चलति। पुनः वयं मूलकथाम् आगच्छामः। तत्र वदति एषः एतां कथां दमनकः करटकमुद्दिश्य उक्तवान्। एतत् श्रुत्वा करटकः आह। एतां कथां श्रुत्वा करटकः आह। करटकः सर्वदा संशयग्रस्तः, तस्य सर्वदा सन्देहः। सः वदति भद्र अस्ति एव, योग्यमस्ति, भवता उक्तं सुष्ठु भवान् वदति, परं तथापि महन्मे भयं, मम भयं तु अधिकमस्ति। किमर्थं? यतः बुद्धिमान् सज्जीवकः रौद्रश्च सिंहः, मम ततः भयमस्ति। कारणम् अत्र सज्जीवको नाम वृषभः, सः बुद्धिमान् अस्ति। सिंहः तु बलवान् अस्ति, रौद्रः अस्ति। यद्यपि ते बुद्धिप्रागल्भ्यं तथापि तं, यद्यपि ते बुद्धिप्रागल्भ्यं तथापि किं भवति? तत्र किमस्ति? यद्यपि ते बुद्धिप्रागल्भ्यं तथापि त्वं पिङ्गलकार्थं वियोजयितुम् असमर्थ एव। पश्यतु, भवान् प्रगल्भबुद्धिः अस्ति, तत्र संशयः नास्ति। तथापि पिङ्गलकात्, सिंहात् तम् इति सज्जीवकं वियोजयितुम् असमर्थ एव। भवान् इदानीं तं तस्मात् विश्लेषयितुं न शक्नोति इति वदति। दमनकः आह, भ्राता असमर्थोऽपि समर्थ एव। सः किं वदति? सः वदति भ्राता अहम् असमर्थः अपि समर्थः अस्मि। तस्य महान् आत्मविश्वासः। सः वदति अरे अहम् असमर्थः परन्तु अहं समर्थः अस्मि। कथं? सः वदति अग्रे सः वदति किं तत्र एकः उपायेन हि यत् कुर्यात् तन्न शक्यं पराक्रमैः काक्या कनकसूत्रेण कृष्णसर्पो निपातितः इति अग्रिमकथायाः आरम्भः। तत्र वदति उपायेन हि यत् कुर्यात् तन्न शक्यं पराक्रमैः। अरे भवान् जानातु, उपायेन यत् कुर्यात् तत् पराक्रमैः न शक्यम्। उपायः बलवान् भवति, पराक्रमः न। स वदति किमस्ति? अतः किमस्ति? स वदति पश्यतु, तत्र उपायेन यत् साधयितुं शक्यते तत् पराक्रमैः साधुं न शक्यते। उपायः बलवान् भवति। यथा कथम्? असमर्थापि काकी, काकी इति काकस्य स्त्रीलिङ्गे, असमर्थापि काकी किं करोति? कनकसूत्रेण कृष्णसर्पः निपातितः। एकेन कनकसूत्रेण, कनकस्य सूत्रेण वलयेन किं कनकसूत्रव्याजेन कृष्णसर्पं मारितवती। सा कृष्णसर्पं संहृतवती इति वदति। एकां कथायाः सूचनां ददाति अत्र। काक्या कनकसूत्रेण कृष्णसर्पो निपातितः इति वदति। कर्टकः पृच्छति, कर्टकाः कथमेतत्? सः अब्रवीत्। कः अब्रवीत्? दमनकः इदानीम् अग्रिमायाः कथायाः आरम्भं करोति। तत् किमस्ति? काकी कनकसूत्र कृष्णसर्पकथा इति अस्ति। अग्रिमकथा अस्ति काकी कनकसूत्र कृष्णसर्पकथा इति अग्रिमा कथा। अग्रिमायाः कथायाः नाम अस्ति काकी कनकसूत्र कृष्णसर्पकथा इति। कथायाः आरम्भं कुर्मः। अस्ति कस्मिंश्चित् प्रदेशे महान् न्यग्रोधपादपः। कश्चन न्यग्रोधवृक्षः अस्ति कस्मिंश्चित् प्रदेशे महान् न्यग्रोधपादपः। तत्र वायसदम्पती प्रतिवसतः स्म। वायसदम्पती इति काकदम्पती। एकः काकः, एका काकी, एवं द्वौ तत्र प्रतिवसतः स्म। अथ तयोः प्रसवकाले वृक्षविवरात् निष्क्रम्य कृष्णसर्पः सदैव तदपत्यानि असञ्जातक्रियाणि एव भक्षयति। पश्यतु, तत्र तौ
तयोः अण्डविसर्जनं भवति। ततः काकशिशुः बहिरायाति। परन्तु काकशिशुः यदा बहिरायाति सा सञ्चरितुं न शक्नोति, उड्डयनं कर्तुमपि न जानाति। तर्हि तस्मिन् समये कश्चन कृष्णसर्पः तत्र उपरि आगच्छति, तान् शिशून् खादति स्म। तयोः प्रसवकाले वृक्षविवरात् क्षम्यतां, म्यूट् कृतवान्, बहु ध्वनिः आयाति स्म। अस्तु, तत्र एवमस्ति, कृष्णसर्पः किं करोति स्म, सदैव तदपत्यानि, कीदृशानि अपत्यानि, असञ्जातक्रियाणि। असञ्जातक्रियाणि इत्युक्ते किमपि क्रियां कर्तुम् असमर्थाः सञ्जाताः तावत्, तादृश शिशून् तदपत्यानि भक्षयति। ततः तौ निर्वेदात् अन्यवृक्षमूलनिवासिनं प्रियसूर्दं शृगालं गत्वा ऊचतुः। बहु दुःखितौ तौ दुःखेन ते किं कृतवन्तौ, तौ निर्वेदात्, दुःखेन निर्वेदात् अन्यवृक्षमूलनिवासिनं, तत्र पार्श्वे अन्यः वृक्षः, तस्य अधः तेषां मित्रमासीत् कश्चन शृगालः, तं शृगालं गत्वा ऊचतुः, भद्र किमेवं विधे सञ्जाते आवयोः कर्तव्यम्। अरे इदानीम् एवमस्ति स्थितिः अस्माकं यदा यदा अपत्यं भवति तदा तदा कृष्णसर्पः आगत्य अपत्यानां खादनं करोति, खादति सः। एवं विधे सञ्जाते आवयोः किं कर्तव्यम् इदानीम् इति। एवं तावत् दुष्टात्मा कृष्णसर्पः वृक्षविवरात् निर्गत्य आवयोः बालकान् भक्षयति इति। किं कर्तुं शक्यते अस्माभिः? कारणम् एवमेवं तावत् दुष्टात्मा कृष्णसर्पः प्रतिवारं वृक्षविवरात् निर्गत्य, वृक्षस्य अन्ते तत्र कोटरः अस्ति, तस्मात् बहिरायाति, तदनन्तरम् आवयोः बालकान् भक्षयति। तत् कथ्यतां, तद्रक्षणार्थं कश्चित् उपायः, तस्य रक्षणार्थं कमपि उपायं वदतु इति। शावकानाम् अपत्यानां रक्षणाय कञ्चित् उपायं वदतु इति वदति। यस्य क्षेत्रं नदीतीरे भार्या च परसङ्गता ससर्पे च गृहे वास कथं स्यात् तस्य निर्वृतिः इति एकं सुभाषितं तत्र उच्यते। नदीतीरे यस्य जीवनं भवति, नद्यां कदापि जलम् उपरि आगन्तुं शक्नोति, तत्र जीवनं कष्टं। यस्य क्षेत्रं नदीतीरे, नदीतीरे यदि क्षेत्रमस्ति तस्य तु स्वामिनः दुःखं तु कष्टमस्ति। यस्य भार्या च परसङ्गता, यदि पत्नी अस्ति परन्तु तस्य परेषु तस्य रुचिः अस्ति, तर्हि तस्य कार्यमपि कष्टमस्ति। ससर्पे गृहे वासः, यस्य गृहे सर्पः अस्ति तस्मिन् गृहे वासः च कथं स्यात् तस्य निर्वृतिः, कथं तस्य जीवने सुखं, तस्य जीवने कथं भवेत् इति वदति। तत्र एवमस्ति, सर्पयुक्ते गृहे वासो मृत्युरेव न संशय, यद् ग्रामान्ते वसेत् सर्पः तस्य सात् प्राणसंशयः इति। तत्र एवमस्ति, सर्पयुक्ते गृहे वासः, यस्मिन् गृहे सर्पः अस्ति तत्र निवासं कुर्वतः किं भवति, जनस्य कुत्र तत्र निस्संशयं तस्य मृत्युः एव, निस्संशयं तस्य मृत्युः एव। पश्यतु, सर्पयुक्ते गृहे वासः मृत्युरेव न संशयः, यद् ग्रामान्ते वसेत् सर्पः तस्य स्यात् प्राणसंशयः। अर्थात् सर्पः ग्रामस्य अन्ते कुत्रापि अस्ति, यदि कुत्रापि अस्ति चेदपि तत्र निवासः किमस्ति, तत्र तत् प्राणसंशयः इति भवति इति सः उक्तवान्। तत्र एवमस्ति, अस्माकमपि तत्र स्थितानां प्रतिदिनं प्राणसंशयः। तौ काकदम्पती वततः आवयोः अपि तस्मिन् वृक्षे इदानीं स्थित्वा अस्माकमपि इदानीं प्राणसंशयः अस्ति। तर्हि शृगालं पृच्छति, भवान् कमपि उपायं सूचयतु इति, कमपि उपायं सूचयतु इति। सः अग्रे इदानीम् उपायं सूचयति शृगालः, किं कर्तव्यमिति
तद् अग्रिमे सप्ताहे वयं पश्यामः। शृगालः अपरां कथां वदति, बककर्कटकथा इति अस्ति। बककर्कटकथा अस्ति, तद् अग्रिमे सप्ताहे वयं पश्यामः। इदानीं वयम् अत्र तिष्ठामः। शान्तिमन्त्रेण समापयामः। भगिनी भवती वदति? आम्, अण्म्यूट् करिष्यामि एकनिमेषः। भवन्तः स्वयम् अण्म्यूट् कर्तुं शक्नोति भवती। न भवति वा?